ನರ गणपताय नमः। ॐ गं गणपताय नमः। ॐ गं गणपताय नमः। ॐ गं गणपताय नमः। अनिर्वाच्यं रूपं स्तवननिकरो यत्र गलितः तथा वक्ष्ये स्तोत्रं प्रथमपुरुषस्यात्र महतः यतो जातं विश्वस्थितिमपि सदा यत्र विलयः सखीदृग्गीर्वाणः सुनिगमनुतः श्रीगणपतिः। जय जय गणनाथ विघ्नविनाशका। जय जय हे रम्बा मंगलदायका। गकारो हे रम्बः सगुण इति पुंनिर्गुणमयो द्विधाप्येको जातः प्रकृतिपुरुषो ब्रह्म हि गणः सचेशश्चोत्पत्तिस्थितिलयकरोऽयं प्रमथको यतो भूतं भव्यं भवति पतिरीशो गणपतिः। गकारः कन्तोऽर्थं गजमुखसमो मर्त्यसदृशो द्कारः कन्थाधो जठरसदृशाकार इति च अथो भावः कट्यां चरण इति हि शोष्य च तमः विभाति तं नाम त्रिभुवनसमं भूर्भुवसुवः। जय जय गणनाथ विघ्नविनाशका। जय जय गौरीतनया वरप्रदायका। ॐ गणपताय नमः। ॐ गणपताय नमः। ॐ गणपताय नमः। ॐ गणपताय नमः। गणाधिक्षो ज्येष्ठः कपिलापरो मङ्गलनिधिः दयालुर्हेरम्बो वरद इति चिन्तामणिरजः वरानीशो ढुम्ब्रिर्गजवदनामा शिवसुतो मयूरेशो गौरीतनय इति नामानि भजति। महेशोऽयं विष्णुः स कविरविरिन्दुः कमलजः क्षितिस्थोऽयं वह्निः श्वसन इति कं त्वद्विरुदधिः कुजस्तारः शुक्रो पुरुरुडु बुधो गुच्चधनदो यमः पाशीकाव्यः शनिरखिलरूपो गणपतिः। मुखं वहं निपादौ हरिरसि विधात प्रजननं रविर्नेत्रे चन्द्रो हृदयमपि कामोऽस्य मदन करौ शुक्रः कट्यामवनिरुदरं भाति दशनं गणेशस्यासन् वै क्रतुमयवपुश्चैव सकलम्। जय जय गणनादा विघ्नविनाशका। जय जय श्रीगणपते भक्तप्रियाकः। शीते भाद्रे मासे प्रतिशरदि मध्याः समये मृदुमूर्धे भिद्या गणपतितौ भुम्रि सदृशीं समर्चत्युत्साह प्रभवति महान् सर्वसदने विलोक्यानन्दस्तां प्रभवति राम विस्मय इति।
गणेशदेवस्य माहात्म्यमेतद्यः श्रावयेद्वापि पठेच्च तस्य क्लेशालयं यान्ति लभेच्च शीघ्रम् श्रीपुत्रविद्यार्थी गृहं च मुक्तिम् ॐ गणपताय नमः ॐ गणपताय नमः ॐ गणपताय नमः